्रह्माण्डमोहनम् नाम श्री कवचम् नारायण उवाच ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोयञ्च भक्तानां कल्पपादपः विचारो नास्ति वेदेषु ग्रहणेस्य स्योर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः मम वक्त्रं सदा पातु ॐ दुर्गायै ततः ॐ दुर्गे रक्षयति च कण्ठम् पातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयम् स्कन्दं पातु निरन्तरं ह्रीं श्रीं क्लिमिति पृष्टम् च पातु मे सर्वतः सदा ्रीं मे पातु हस्तम् श्रीमिति सन्ततम् श्रीं ह्रीं क्लीं पातु सर्वाङ्गम् स्वप्ने जागरणे तथा माम् प्रकृतिः पातुः पातु वह्नौ चण्डिका दक्षिणे च महेश्वरी वारुण्याम् पातु वाराही वायव्याम् सर्वमङ्गला उत्तरे वैष्णवी पातु तथैशान्याम् शिवप्रिया जले स्थले चान्तरिक्षे पातु माम् जगदम्बिका इति ते कथितम् वत्स कवचम् च सुदुर्लभम् यस्मै कस्मै न दातव्यम् प्रवक्तव्यम् न कस्यचित् गुरुमभ्यर्च्छविधिवद्वास्त्रालङ्कारचन्दन्यै कवचंधारयोद्यस्तु सोऽपि विष्णुर्न संशयः इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारदनारायणसंवादे दुर्गोपाख्याने सप्तषष्टितमोऽध्याये ्रह्माण्डमोहनं नाम श्रीदुर्गाकवचम् कुब्जिकातन्त्रोक्त श्रीदुर्गाकवचम् ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं पठित्वा पाठयित्वा च नरोमुच्चेतसङ्कटात् अज्ञात्वा कवचं देवी दुर्गामन्त्रञ्च योजपेत् स नाप्नोति फलम् तस्य परत्र नरकम् व्रजेत् उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुषीखेचरी पातु कर्णौ चत्वरवासिनी सुगन्धा नासिके पातु वदनम् सर्वधारिणी चण्डिका देवी ग्रीवाम् सौभद्रिका तथा अशोकवासिनी चेतो द्वौ बाहू वज्रधारिणी हृदयं ललिता देवी उदरं सिंहवाहिनी कटिम् भगवती देवि द्वाऊरूविन्ध्यवासिनी महाबला च जङ्गे द्वे पादौ भूतलवासिनी एवं स्थितासि देवि त्वम् त्रैलोक्यरक्षणात्मिके रक्ष सर्वगात्रेषु दुर्गे देवी नमोस्तुते ते इति कुब्जिकातन्त्रोक्त श्री दुर्गाकवचम्